हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि दुसो रूपम देहि जयम देहि यशो देहि दुसो जहि। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। विद्या प्रवीणाय हनुमते नमः। महत् सौभाग्यात् अद्याहं पुनः कारक प्रकरणम् अध्यापयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। नवरात्रौ यतः अवकाशः आसीत् अथ च नवरात्रतिथौ भवन्ति कानिचित् कार्याणि साधनाभूतानि। तदर्थं पाठः नैव पाठं पाठितवान्। अद्याहं पुनः पूर्ववत् इदं कारकप्रकरणम् अध्यापयितुं भवतां समेषां पुरतः उपस्थितः अस्मि अहम्। यथा भवन्तः जानन्ति यद् जासि निप्रहण नाटक क्राथ पिशां हिंसायाम् इत्यस्मात् अनुशासनात् पाठः भविष्यति। अतः अहं पाठनात् पूर्वं यतः पुनः उपस्थितोऽस्मि यतः सर्वप्रथममहम् अस्य गणस्य ये संयोजकाः, अस्य गणस्य ये परामर्शकाः, अस्य गणस्य ये संरक्षकाः सन्ति तेषां समेषाम् अहं हृदयेन स्वागतं करोमि। अनन्तरं च साक्षात् स्वकीयं विषयम् उपस्थापयामि। तत्र जासि निप्रहण नाट क्राथ पिशां हिंसायाम्। अस्मिन् सूत्रे हिंसायाम् इति एकं पदं विद्यते यस्य अर्थः भवति हिंसा इति। तत्र हिंसापदेन अस्मिन् सूत्रे कस्य ग्रहणं तत्र इदमेव ज्ञातव्यं यदत्र हिंसापदेन प्राणान्तवियोगः एव हिंसापदेन ग्राह्यः। यतोहि कारणं किमस्ति यद् हिंसा नानाविधा भवति। शारीरिकी हिंसा भवति, मानसिकी हिंसा भवति, वाचा हिंसा भवति, वाचिकी अपि हिंसा भवति। अर्थात् मनसा अर्थात् शरीरेण यदि कश्चन ताडयति चेत् सापि हिंसा, वाचा कश्चित् वदति चेत् सापि हिंसा, अथ च मानसिकी अपि हिंसा भवति। परञ्च अत्र हिंसापदेन प्राणान्तवियोगः, प्राणवियोगानुकूलव्यापारः, प्राणवियोगः एव हिंसापदेन ग्राह्यः। यदा हिंसा अर्थः विद्यते तदा षष्ठी विभक्तिः भवति। अनेन सूत्रेण कुत्र षष्ठी विभक्तिः भवति तदा इदमेव ज्ञातव्यं यत् कर्मणि कारके षष्ठी विभक्तिः भवति। किन्तु कर्मणि कारके षष्ठी विभक्तिः भवति इति कथ्यमाने कर्मत्वं च यद् किंचित् क्रिया निरूपितमेव भवति। अतः कस्याः क्रियायाः कर्मणि कारके अनेन अनुशासनेन षष्ठी विभक्तिर्विधीयते इति जिज्ञासायामेव केचन धातवः उक्तवन्तः आचार्याः। ते च धातवः सन्ति जासि निप्रहण नाट क्राथ पिश इति। तत्र जासि धातुः, निप्रहणिति, नाट क्राथ पिब एते धातवः सन्ति। तत्र हिंसायामिति विशेषणं किमर्थं दत्तं यत् हिंसार्थे एव एतेषां धात्वर्थक्रिया निरूपितं यत् कर्मत्वं तस्मिन् कर्मणि षष्ठी विभक्तिः भवति। तत्र कारणं किमस्ति यद्
जसु धातुः अनेके अर्थे विद्यते। जसु हिंसायाम इति वर्तते, जसु ताडने वर्तते। तो जसु हिंसायाम जसु हिंसायाम यह धातु पाठे जसु हिंसायाम इत्येकः धातुः। जसु ताडने इति चुरादिगण पठितः द्वितीयः धातुः वर्तते। अथ च दिवादिगणे पठितः धातुः वर्तते जसु मोक्षणे इति। एवं रीत्या अर्थत्रये अयं जस धातुः विद्यते। जसु हिंसायां साक्षात् तत्र हिंसा पदम उपात्तं वर्तते धात्वर्थे। अथ च द्वितीयः धातुः विद्यते जसु ताडने इति। ताडनमपि हिंसा, चुरादिगण पठितः इयं धातुः। अथ च तृतीयः धातुः जसु एव तृतीयः धातुः विद्यते दिवादिगणे पठितः धातुः जसु मोक्षणे इति। यदि सामान्यतया इदम् उच्येत या सामान्यतया इदं कथ्यते चेत यद जस धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि तस्य कर्मणः सैसत्वेन विवक्षायां षष्ठी विभक्तिः भवति या तस्मिन् कर्मणि कारके षष्ठी विभक्तिः भवति। यदि सामान्यतया उच्यते तदा मोक्षणार्थकः दिवादिगण पठितः यह जस धातुः विद्यते तद्धात्वर्थ क्रिया निरूपित कर्मणि अपि षष्ठी विभक्ति स्यात् तन मा भूत एतदर्थं सूत्रे हिंसायामित्यनेन पदेन अर्थः निर्धारितः। अर्थात यदा जस धातुः हिंसार्थकः विद्यते, यदा जस धातुः हिंसा रूपार्थ बोधकत्वेन विद्यते तदा एव जस धात्वर्थ क्रिया निरूपितस्य कर्मणः से दिवादिगण पठितः तृतीयः धातुः तत्र सर्वत्र समाना एव आनुपूर्वी विद्यते। आनुपूर्व्यामपि न भेदः, मात्र भेदः वर्तते अर्थे। एवं रीत्या जसु ताडने ताडनार्थकः यः जसु धातुः अथ च हिंसार्थकः यः जसु धातुः दिवादिगण पठितः चुरादिगणे पठितश्च तद्धात्वर्थ क्रिया निरूपित कर्मणि एव षष्ठी विभक्तिः भविष्यति। मोक्षणार्थकः दिवादिगण पठितः यः मोक्षणार्थकः जस धातुः विद्यते तद्धात्वर्थ क्रिया निरूपिते कर्मणि षष्ठी विभक्तिः न भविष्यति। एवमेव धातुः विद्यते नाट इति धातु, एवमेव क्राथ इति पिसपेषणे इति धातुः। तत्र तत्र धातुः विद्यते नाट्र इति। तत्र नाट्र धातोरपि यदा हिंसारूपः अर्थः विद्यते तदा एव तद्धात्वर्थ क्रिया निरूपिते कर्मणि षष्ठी। एवमेव क्राथ धातुरपि हिंसार्थकः एव गृह्यते, एवमेव पिस धातुरपि हिंसार्थकः एव गृह्यते। एवं रीत्या किमागतं जास इति इकस्तिपौ धातु निर्देशः कृतः वर्तते। जास इति मूल धातुः विद्यते जसु मोक्षणे, मूल धातुः विद्यते जसु इति। जसु धातुः अर्थत्रये तत्र इकस्तिपौ धातु निर्देशः कृतः अथ च जास इति निर्देशः कृतः। मात्र यदि इकस्तिपौ धातु निर्देशः इति स्वीक्रियते तो जसु इति धातुना यदा स्तिप अथवा इक प्रत्ययः क्रियते तदा जसि इत्येवं स्वरूपं भविष्यति, किंतु सूत्रे जासि इति। तो जासि इति निर्देशः कथम उपपद्यते? यदा जसु धातोः णिच प्रत्ययः क्रियते तदा एव उपधायाः वृद्धौ कृते सति जासि इति निर्देशः। अतः सूत्रे जासि इति निर्देश सामर्थ्यात् चुरादिगण पठितः यः जसु ताडने इति धातुः तस्यैव धातोः ग्रहणं भविष्यति। जसु हिंसायां यः धातुः विद्यते
तस्यापि अपि ग्रहणं न भविष्यति। यतोहि कारणं किमस्ति, कारणमिदमस्ति यद् णिच् प्रत्ययः कस्मात् धातुः भवति। णिच् प्रत्ययः व्याकरणे द्विविधः। एकः तत् प्रयोजको हेतुश्च हेतुमति च इत्यनेन भवति हेतुमदभावे। द्वितीयश्च णिच् प्रत्ययः चुरादिगण पठिताः ये धातवः सन्ति तेभ्यः धातुभ्यः स्वार्थे अपि णिच् प्रत्ययः भवति। अत्र हि हेतुमति च इति सूत्रेण णिच् न कृतः वर्तते, किन्तु स्वार्थिकः णिच् विद्यते। स्वार्थिकः णिच् कुत्र भवति? स्वार्थिकः णिच् चुरादिगण पठितेभ्यः धातुभ्यः एव भवति। एवं रीत्या जास् इति निर्देश सामर्थ्यात् जसु ताडने इति ताडनार्थकः यः जसु धातुः चुरादिगण पठितः तस्य चुरादिगण पठितस्यैव ग्रहणं भविष्यति, अन्यस्य ग्रहणं नैव भवति। उदाहरणं दत्तं चौरस्य उज्जासनम् इति। तो चौरस्य उज्जासनम् अथवा चौरस्य उज्जासयति इदमपि उदाहरणं भवितुम् अर्हति। विचारयन्तु, कौमुदीकारेण चौरस्य उज्जासनम् इति उदाहरणं दत्तम्, अन्येन आचार्येण चौरस्य उज्जासयति इति उदाहरणं दत्तम्। किं भेदः? उज्जासयति उज्जासनम् उपसर्गे अथ च धातौ न कश्चन भेदः। उज्जासनम् इत्यत्र यः उत पूर्वकः जस् धातुः, उज्जासयति इत्यत्रापि उत पूर्वकः जस् धातुः एव। तर्हि जासयति उज्जासनम् इति कः भेदः? दीक्षितेन उज्जासयति इति क्रियावाचकं पदं परित्यज्य उज्जासनम् इति कृदन्तीय प्रत्ययेन निष्पन्नं यत् सिद्धारूप क्रियावाचकं पदं विद्यते तस्य उदाहरणं दत्तम्। विचारयन्तु, यतोहि अनेन सूत्रेण जस धात्वर्थ क्रिया हिंसार्थकः यः जस धातुः ताडनार्थको वा यः जस धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि कारके एव जास निप्रहणनाटक्राथ पिशाम हिंसायाम इत्यनेन सूत्रेण षष्ठी विधीयते। तत्र कर्मत्वम् आवश्यकम्। यत्र षष्ठी अभीष्टा अस्ति, यत्र षष्ठी इष्यते, यस्मिन् पदे षष्ठी इष्यते तत्र कर्मत्वं कर्म कारकम् आवश्यकम्। यतोहि अनेन सूत्रेण कर्मणि कारके एव षष्ठी विभक्तिर् विधीयते। एवं रीत्या उज्जासनम् इत्यत्र उत्पूर्वक जस धातोः ल्युट् प्रत्यये कृते सति उज्जासनमिति शब्दः निष्पद्यते। तत्र उज्जासनम् इत्यस्य उज्जासनमिति तु धातुः न विद्यते, धातुः तु विद्यते जस् एव। तत्र भावार्थकः ल्युट् प्रत्ययः स्वीकर्तव्यः। यदा भावार्थकः ल्युट् प्रत्ययः स्वीक्रियते तदा उत उपसर्गक जसु धातोः यः अर्थः तदर्थस्यैव बोधकः अथवा तदर्थकः एव ल्युट् प्रत्ययः भविष्यति भावार्थकः। यतोहि भावार्थक प्रत्ययानां प्रकृत्यर्थातिरिक्तः अर्थः न भवति। एवं रीत्या तत्रापि प्रकृत्यर्थ ल्युट् प्रत्ययस्य प्रकृतिभूतः यः धातुः उत उपसर्गक जस् धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्म चौर इति तस्मिन् कर्मणि कारके अनेन सूत्रेण जास निप्रहण इति सूत्रेण षष्ठी विभक्तिः क्रियते। यदि उज्जासयति इति क्रियावाचकं पदं दीयते तदा इदं न वक्तव्यं भवति यद् ल्युट् प्रत्ययः भावे ल्युट् प्रत्ययस्य प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं यत् कर्मत्वं तस्मिन् कर्मणि कारके षष्ठी विभक्तिः भवति इति।
अतः उज्जासयतीति क्रियावाचक पद समभिव्याहारे उज्जासयतीति क्रियावाचक पदस्य वाक्योपादाने अस्पष्टता भवति। एवं रीत्या चौरस्य उज्जासनम् इति चौर इति कर्मवाचकं पदं कारकं विद्यते, अतो अत्र षष्ठी। द्वितीयं दत्तं निप्रहण इति, तत्र धातुः विद्यते हन् इति। निप्रहण इत्यत्र धातुः विद्यते हन्। हन् धातोः हिंसा अर्थः, अतः हिंसा च प्राणवियोगानुकूलो व्यापारः। एवं तर्हि उपसर्गः विद्यते नि इति उपसर्गः प्रा इति उपसर्गः। तत्र निप्रहण इति शब्दः उपात्तः वर्तते सूत्रे। अत्र भवति काचित् शंका यत् यत्र निप्रा इत्येतत् संघात पूर्वकः हन् धातुः भविष्यति, यत्र निप्रा इत्येतत् संघात पूर्वकः हन् धातुः भविष्यति तत्रैव हन् धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि कारके अनेन सूत्रेण षष्ठी भविष्यति। अथवा प्राउपसर्ग विशिष्टः हन् धातुः अथवा नीत उपसर्ग विशिष्टः धातुः अर्थात प्राइत्युपसर्ग विशिष्टे हन् धातु समभिव्याहारेपि तद्धात्वर्थ क्रिया निरूपिते कर्मणि षष्ठी भविष्यति अथवा संघातस्यैव ग्रहणं भवति इति मनसि अस्ति प्रश्नः। यतोहि आचार्येण सूत्रकारेण निप्रहण इति शब्दस्य उपादानं कृतं। तर्हि निप्रहण इति शब्दोपादाने अवश्यमेव मनसि अयं विचारः भवितुमर्हति, अयं विचारः उत्पद्यते यत् किम् अभिनिविशश्च इतिवत् किम् अभिनि एतत् संघातपूर्वकस्य यथा तत्र विषधातोः ग्रहणं किं तद्वत् निप्रा इत्येतत् संघातपूर्वकः एव हन् धातोः ग्रहणं भवति अथवा व्यत्यासे सत्त्वेपि किं हन् धात्वर्थ क्रिया निरूपिते कर्मणि षष्ठी विभक्तिर्भविष्यति न वा इति प्रश्नं मनसि निधाय एव दीक्षितेन कौमुद्याम् उत्तरं दीयते यद् निप्रौ संहतौ विपर्ययस्तौ, तौ पदेन निप्रौ इति। तर्हि संहतौ अर्थात निप्रा इत्येतत् संघात पूर्वकः यदि हन् धातुः तदापि हन् धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि षष्ठी भवति। विपर्ययस्तौ, विपर्ययः विपरीतः, विपरीतः अर्थात निप्रा नास्ति, प्राउपसर्गस्य प्राइत्युपसर्गस्य पूर्वं प्रयोगः, नीत्युपसर्गस्य परप्रयोगः। अतः प्राणी इति यदि भवति निप्रौ इत्यस्य स्थाने प्राइत्युपसर्गस्य पूर्वप्रयोगः क्रियते, नीत्युपसर्गस्य पश्चात् प्रयोगः क्रियते तदापि हन् धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि कारके षष्ठी विभक्ति भवति। अतः उक्तं निप्रौ संहतौ अर्थात संघात पूर्वक सत्त्वेपि भवति। अथ च विपर्ययस्तौ, तौ निप्रौ विपर्ययौ भवतः चेत तदा अपि षष्ठी विभक्तिः हन् धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि भवति। एवमेव पुनः मनसि शंका, पुनः मनसि विचारः यद् किं भवतु निप्रा इत्येतस्य निप्रा इति संघातः भवितव्यः अथवा विपर्ययौ इति पदेन विप्रा नि इति इत्यस्य संघातः भवितव्यः। अर्थात यत्र संघातरूप क्रमेण येन क्रमेण सूत्रकारेण उच्चारणं कृतं निप्रा इति निप्रहण इत्यत्र तेन क्रमेण क्रियावाचक पदसत्त्वे षष्ठी भवति। अथवा विपर्ययौ, तो विपर्ययौ प्राणी इत्येतद् भवतु किन्तु उभयोः उपसर्गयोः सत्त्वे एव षष्ठी विभक्तिः भविष्यति अथवा व्यस्तेपि भवति। व्यस्ते अर्थात एकैक प्रयोगेपि भवति, एकैकशः अपि प्रयोगे किं षष्ठी विभक्तिः भवति
हन धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि इति शंका अस्ति मनसि तस्याः शंकायाः अपि समाधानं दीक्षितः करोति यद व्यस्तौ वा। व्यस्तौ अर्थात समस्तः व्यस्तः इति। तो व्यस्तः अर्थात पृथक पृथक, समस्त इति समुदायः, व्यस्तः अर्थात एकैकशः, पृथक पृथक इति। अर्थात यदि नि पूर्वक हन धातुः विद्यते, प्रापूर्वक हन धातुः विद्यते, अथवा नि प्रापूर्वक हन धातुः विद्यते, अथवा प्राणि पूर्वक हन धातुः विद्यते, एवं रीत्या निप्रहण इति शब्दस्य चत्वारि उदाहरणानि भवितुं शक्नुवन्ति अथवा चत्वारि उदाहरणानि भवन्ति। तदेव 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 उदाहरणं दीयते। अमुं प्रश्नं मनसि निधाय एव उदाहरणं दीयते। चौरस्य निप्रहणनं पूर्वं संहतौ इत्यस्य उदाहरणं दत्तम्। अर्थात नि प्रा इत्येतत् संघात पूर्वकः धातुः विद्यते। निप्रहणनम् इत्यत्र हन धातुः विद्यते, तत्रापि लुट् प्रत्ययः। तद्धात्वर्थ क्रिया निरूपितं कर्म विद्यते चौर इति। अतः चौर रूपे कर्मणि षष्ठी विभक्तिः चौरस्य निप्रहणनम्। एवमेव विपर्ययः जातः। प्राइत्युपसर्गस्य पूर्वं प्रयोगः, नीत्युपसर्गस्य अनन्तरं प्रयोगः प्रणिहननम्। प्रणिहननम् निप्रहणम् इत्यनेन विपर्यये कृते सति प्रणिहननम् प्राइत्युपसर्गः पूर्वमस्ति, अथ च नीत्युपसर्गः अनन्तरमस्ति, तो प्रणिहननम्। तो प्रणिहनन इत्यत्रापि हन धात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि षष्ठी भवति चौरस्य प्रणिहननम्। इदानीं व्यस्तयोः उदाहरणं दीयते यद् निहननं प्रहणनं वा। निहननम् अत्र निपूर्वक हन धातुः, प्रहणनम् इत्यत्र प्रापूर्वक हन धातुः। एवं रीत्या निहननम् इत्यत्रापि षष्ठी विभक्ति तस्मिन् कर्मणि कारके, प्रहणनम् इत्यत्रापि निप्रहणनं प्रणिहननम् उभयत्र अर्थात चत्वारि उदाहरणानि भवन्ति। यतेव दत्तं चत्वारि उदाहरणानि। अनन्तरं विद्यते प्रहणन इत्यत्र नाट इति। तो धातुः विद्यते नट अवस्कन्दने। धातुः विद्यते नट अवस्कन्दने। अत्रापि विचार्यताम् उदाहरण धातुः अस्ति नट अवस्कन्दने। अत्रापि सूत्रकारेण उदाहरणं दत्तं नाट इति। नट इति न दत्तम्, उदाहरणं नाटयति इति। तो नाटयति इत्यत्र नाटयति इति क्रियावाचकस्य पदस्य यदि साधुत्वं विचार्यते तदा अस्य क्रियावाचकस्य पदस्य साधुत्व प्रणाली तदा एव भवितुमर्हति, तदा एव सम्यक् भविष्यति यदा नट धातोः णिच प्रत्ययः स्वार्थिकः णिच प्रत्ययः क्रियते, तदा उपधायाः वृद्धौ कृते सति नाट इति भवति। पुनश्च प्रथमायाः एकवचने प्रथम पुरुषैकवचने नाटयति इति। तो यतः सूत्रकारेण स्वस्मिन् सूत्रे नाट इति उदाहरणं दत्तम्, अतः अवस्कन्दनार्थकः यः नट धातुः तस्य नट धातोरपि चुरादिगण पठितः हिंसार्थकः यः नट धातुः तस्यैव ग्रहणं भवति। एवं अतएव उदाहरणं दत्तं चौरस्य उन्नाटनम्। तो नट धातु यद्यपि हिंसार्थकः नास्ति, अवस्कन्दने विद्यते, तथापि यदा उत इति उपसर्गस्य समभिव्यहारः क्रियते तदा उपसर्गो हि धात्वर्थः बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत् इति सिद्धान्तरीत्या उन्नाटयति अथवा उन्नाटनमिति एतद् क्रियावाचकात् पदादपि उत उपसर्गक नट धातुना अपि हिंसायाः प्रतीतिः जायते। एवं रीत्या उत्पूर्वकः यः नट धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्म, उत्पूर्वक यह नट धातुः
तद्धातुर्थ क्रिया निरूपितम यत कर्म तस्मिन् कर्मणि कारके षष्ठी चौरस्य उन्नाटनम एवमेव क्राथ धातु विद्यते क्राथ इति। तो क्राथ इति धातु विद्यते किं क्रथ उदाहरणम अत्र सूत्रे निर्दिष्टं क्राथ इति। अतः क्राथयति इति क्रियावाचकस्यापि पदस्य चुरादिगण क्रथ धातोः स्वीकारे एव क्राथयति इति भवितुमर्हति। अतः चुरादिगण पठितस्यैव धातोः अत्रापि ग्रहणं भवति क्राथयति चौरस्य क्राथनम् इति। एवमेव पिश धातुः वर्तते पिष्ट पेषणे पिश धातुः पिश धातुः तो पिश धातुः इत्यत्रापि पेषणमर्थः अत्रापि हिंसा। तो यदा हिंसा प्रतीयते तदा तो अत्र षष्ठी। तो पिश धातोरपि लुट् प्रत्यय कृते सति पेषणमिति भवति अथवा पिनष्टि इति। अथवा क्रियावाचकं पदं यदा प्रयुज्यते तदा पिनष्टि। तो चौरस्य पिनष्टि बृखलस्य पिनष्टि अथवा बृखलस्य पेषणं चौरस्य पेषणं। तत्र पिश धात्वर्थ क्रिया निरूपितं कर्म विद्यते वृषल पदे अथवा चौर पदे तस्मिन् कर्मणि कारके षष्ठी विभक्ति। तो वृषलस्य प्रेषणं चौरस्य पेषणम् इति। अग्रे उदाहरणं दत्तं हिंसायामिति किम्। तो हिंसायामिति किम् अर्थात जास निप्रहण नाट क्राथ पिशाम हिंसायामित्यस्मिन् सूत्रे हिंसायामिति पदं न दीयते चेत् तदा का हानिः। यतोहि विचारयन्तु एकः खलु सिद्धान्तः यद् सिद्धे सति आरभ्यमाणः विधिः नियमाय कल्पते। यदि अस्मिन् सूत्रे हिंसायामिति पदं न दीयते तदा मोक्षणार्थकस्य निवृत्तिः कथं भविष्यति। अतः जसु मोक्षणे इति धातुः विद्यते तो मोक्षणार्थस्य निवृत्तिः कथं भविष्यति। तो यदि अन्यगण पठितानां धातूनां या अन्यार्थे पठितानां धातूनां योगे षष्ठी विभक्तिः मा भूत एतस्य कृते हिंसायामिति पदम् आवश्यकं। हिंसायामिति सप्तमी विषये सप्तमी हिंसा विषये एवं रीत्या अहिंसार्थकाः तत्समानार्थक तदानुपूर्वीकः यः धातुः तदानुपूर्वीकः तद्भिन्नार्थकः यः धातुः। यथा जसु इति वर्तते गणत्रये जसुत्व इत्याकारकान्पूर्भिः तत्र विद्यते। तो गणत्रयेपि यः जसु धातुः तत्र आनुपूर्वी समाना एव विद्यते। एवं रीत्या किंतु अर्थः भिन्नः भिन्नः। अतः भिन्नार्थकः यः जस् धातुः समान पूर्विकत्वे सति भिन्नार्थकः यः जस् धातुः तस्मिन् कर्मणि कारके षष्ठी व्यावृत्त्यर्थं हिंसायाः चरितार्थत्वात् कथं प्रश्नः क्रियते हिंसायामिति किमिति। तत्र इदमेव कारणं यद् सूत्रकारेण भवतु गणत्रये जसु धातुः भवतु गणत्रये नट धातुः नटवृत्तौ नट स्कंदने नटवृत्तौ नट अवस्कंदने अथ च स्रथ क्लथ क्रथ क्लथ इत्यादि हिंसार्थाः भवतु अन्ये धातवः भवन्तु अन्ये धातवः। किन्तु प्रकृते कारणं किमस्ति यद् सूत्रकारेण सूत्रे यत् पदं निर्दिष्टं तत् पदस्य साधुत्वं तु चुरादिगण पठिते एव भवितुमर्हति। यतोहि सूत्रे जासि इति निर्दिष्टं सूत्रे निप्रहण इति निर्दिष्टम् अथ च
क्राथ नाट इति। तत्र नाट क्राथ जासि इति पदत्रयस्य साधुत्वस्य विचार्यमाणे चुरादिगण पठितानाम एव धातूनां ग्रहणं भविष्यति। अन्यस्मिन् गणे या गणान्तरे पठिताः ये धातवः तेषां धातूनां ग्रहणं स्वतः एव न भविष्यति। तत्र किमर्थं हिंसायामिति पदम् गणान्तरस्य ग्रहणं तत्र धातुत्रय मध्ये तु अयं विचारः कर्तुं शक्यते, किन्तु हन धातोः पिस धातोः न हि चुरादिगणे पठितः। परञ्च पेषणम् एव द्विविधं भवति। एकं पेषणं हिंसार्थकः, अपरञ्च पेषणं न हिंसार्थकः भवति। कथं? यदा शुष्कान्नं कश्चन जनः शुष्कान्नं पिनष्टि, यदि कश्चन जनः शुष्कान्नं पिनष्टि चेत तदा न हिंसा। यदि जलयुक्तं यदि च शुष्कान्नं नास्ति चेत तदा तस्य अन्नस्य पेषणे हिंसा भविष्यति। एवं रीत्या पिस धातुः शुष्कान्न विवक्षायां पिस धातोः कर्म यदा शुष्कान्नं विवक्षते तदा हिंसार्थकः नास्ति, यदा च न शुष्कान्नं विवक्षते तदा हिंसार्थको भविष्यति। एवं रीत्या यत्र हिंसार्थकः एव तत्रैव षष्ठी स्यात्, यत्र हिंसा न प्रतीयते पिस धातुना तत्र षष्ठी मा भूत किंतु द्वितीया एव स्यात्। अतएव दीक्षितेन उदाहरणं हिंसायां किम इत्यस्य उदाहरणं मात्र पिस धातोरेव दत्तम्, अन्येषां धातूनाम् उदाहरणं नैव दत्तम्। यतोहि हन धातुः हिंसार्थके एव प्रसिद्धः। यद्यपि गतिः विद्यते हन धातोरर्थः, किंतु गतौ हन धातुः अप्रसिद्धः। गत्यर्थे हन धातोः प्रयोगः नैव भवति अनविधानात् इति। एवं रीत्या हन धातुः हिंसार्थकः एव, अतः न सः व्यभिचारी। हिंसार्थातिरिक्ते धातोः शक्तिरेव नास्ति। एवं रीत्या हन धातोः व्यावृत्तिर्भविष्यति। एवमेव यद धातुत्रयं यद जास नाट क्राथिति, जास नाट क्राथिति यतः णिच प्रत्यये नैव एतेषां साधुत्वं जासीति शब्दस्य नाटिति नाटयति जासयति उज्जासयति इत्यादि यद उदाहरणं दत्तं तर्हि णिच साहचर्यात् णिच प्रत्ययं दृष्ट्वा इदं वक्तुं शक्यते यद चुरादिगण पठितानामेव धातूनां ग्रहणं भविष्यति। तर्हि गणान्तर पठितानां धातूनां ग्रहणाभावे हिंसार्थकः इति कथनम् अनर्थकम्। अतएव एतद् उदाहरणं दत्तं यः धातुः न चुरादिगणे पठितः, चुरादिगण पठितः पिस धातुः नास्ति, अथ च यत्र कर्म विवक्षया हिंसापि प्रतीयते अथ च कदाचित् हिंसा न प्रतीयते। यदा पिस धातोः कर्म शुष्कान्नं विवक्षते तदा न हिंसा प्रतीयते। यदा च शुष्कान्नातिरिक्तम् अन्नं विवक्षते कर्म पदेन पिस धात्वर्थ क्रिया निरूपितं यत् कर्म तेन कर्मणा तदा हिंसा प्रतीयते। अतः यदा हिंसा प्रतीयते तदा एव षष्ठी स्यात्, यदा हिंसायाः न प्रतीतिः तदा षष्ठी मा भूत् किंतु द्वितीया स्यात्। एतदर्थमेव सूत्रे
हिंसा ग्रहणं कृतं तदेव उक्तं हिंसायां किं धानापेषणम् धानापेषणमिति अत्र षष्ठी विभक्तिः न जाता। अग्रिममनुशासनमस्ति व्यवह्रिपणोः समर्थयोः। अत्र हि अस्मिन् सूत्रे यद्यपि समर्थपदं बहुषु सूत्रेषु आगतं, समर्थस्य परिभाषापि भिन्ना भिन्ना वर्तते, किंतु अत्र समर्थः न हि समर्थः पदविधिः इतवत् समर्थः पदविधिः इति सूत्रे समर्थपदस्य समर्थपदजन्यः यः अर्थः तदर्थकः नास्ति। समर्थानां प्रथमादवा इत्यस्मिन् सूत्रे इत्यस्मिन् सूत्रे समर्थपदजन्यः यः अर्थः समर्थपदेन यस्यार्थस्य प्रतीतिः तदर्थः न गृह्यते, किन्तु अत्र समर्थपदेन समानः अर्थः समर्थः इति। समानः अर्थः समर्थः अर्थात एकार्थकः। एवं रीत्या अत्र यत् समर्थपदं तत् समर्थपदजन्यः अर्थः समानार्थकः। एवं रीत्या समर्थयोः तयोः समर्थयोः समानः अर्थः समर्थः य समानौ अर्थौ यस्य सः समर्थः तयोः समर्थयोः ययोः धातोः समानार्थकत्वं विद्यते। भिन्नानुपूर्विकत्वेपि ययोः धातोः समानार्थकत्वं विद्यते, तयोः धातोः ग्रहणं भवति अस्मिन् सूत्रे। तौ च धातौ कौ अस्तः इति जिज्ञासायाम् उक्तं व्यवह्रिपणोः, अर्थात बी अव उपसर्गक ह्री धातुः अथ च पण धातुः। व्यवह्री धातोः व्यवोपसर्गक ह्री धातोः यः अर्थः सः एव अर्थः पण धातोः। एवं रीत्या व्यवह्रियपणोः समानार्थकत्वात् तस्मिन् कर्मणि कारके षष्ठी विभक्तिः भवति। इदानीं प्रतिपादनीयं यद् व्यवहि धातोः कः अर्थः, पण धातोश्च कः अर्थः। येन कारणेन उभयोः धातोः समानार्थकत्वमिति इति मनसि निधाय स्वयमेव ग्रन्थकारः कथयति यत् द्यूते क्रय विक्रय व्यवहारे अनयोः तुल्यार्थता। अनयोः धातोः यः अर्थः सः अर्थः समानः, सः समानार्थकः एव, सः अर्थः एकः एव, एकः अर्थात् समानः एव। व्यवहि इति धातोः यः अर्थः पण धातोः अपि सः अर्थः। तो तर्हि पण धातोः कः अर्थः, व्यवह्री धातोः कः अर्थः, तो तदेव उक्तं यत् द्यूतव्यवहारे। अत्र द्यूतव्यवहारे इति क्रीडा, द्यूतक्रीडा भवति। तो द्यूतक काचित् क्रीडा, तस्यां क्रीडायां क्रीडार्थे विद्यते, द्यूतक्रीडार्थे विद्यते सः एव अर्थः व्यवह्रि धातोः। व्यवहरति अथवा पणते इति। एवं रीत्या क्रय विक्रय व्यवहारे द्यूते क्रय विक्रय व्यवहारे उभयोः धातोः समानार्थकत्वम् अतः व्यवह्रिपूर्वक धातोः व्यवह्रिपूर्वकः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्म, अर्थात व्यापारजन्य यत् व्यापारजन्यं यत् फलं तत् फलस्य यः आश्रयः
तस्मिन् कर्मणि षष्ठी विभक्ति भवति। उदाहरणं दत्तं सतस्य व्यवहारणं पणनं वा। सतस्य व्यवहारणं अत्रापि व्यवहरति पणते, पण धातोः क्रियावाचकं पदं भवति पणते, व्यव उपसर्गक ह्री धातोः क्रियावाचकं पदं भवति व्यवहरति। किन्तु दीक्षितेन न कदापि दीयते क्रियावाचकं पदं, किन्तु व्यवहरणम्। अत्र किञ्चित् रहस्यमस्ति यत् यदा काशिकाकारेण सतस्य व्यवहरति, सतस्य पणते इत्यादि उदाहरणं दत्तं। कारणं किमस्ति यद् दीक्षितेन क्रियावाचकं पदं परित्यज्य भावार्थकेन लिट् प्रत्ययेन प्रातिपदिकं निष्पाद्य उदाहरणं दीयते। कथयिष्यामि अग्रे। अतः व्यवहरणं तो वि अव उपसर्गकः यह ह्री धातुः लिट् प्रत्ययः क्रियते, भावे व्यवहरणमिति भवति। अनन्तरं तद्धात्वर्थक्रिया निरूपितं कर्म विद्यते, या तद्धात्वर्थक्रिया निरूपितं यत् कर्म तत्कर्म कारकम् अस्ति सत् इति। अतः तस्मिन् कर्मणि कारके सत् इति पदे षष्ठी विभक्ति सतस्य व्यवहरणम् अथवा सतस्य पणनम् अथवा सतस्य पणते इति। अत्र समर्थयोः इति किम्? समर्थयोः इति समानौ अर्थौ ययोः तौ तयोः समर्थयोः यदा विचारयन्तु लोके क्रीडा अपि सत्पदम् अत्र द्रव्यवाचकम्, क्रय विक्रय व्यवहारः अपि द्रव्येणैव संभवति लोके। क्रीडा द्यूतक क्रीडा या भवति सा द्यूतक क्रीडा अपि द्रव्येणैव संभवति, रूप्यकेणैव संभवति, रूप्यकैरेव संभवति। अतः अतएव एवं भूतम् उदाहरणत्वेन एवं भूतं कर्म पदं दीयते। एन कर्म पदेन द्यूतक क्रीडायाः अथ च व्यवहारस्य क्रय विक्रय रूप व्यवहारस्य प्रतीतिः स्यात्। अतएव सतीति पदम् उपात्तं सतस्य व्यवहरणं पणनं वा। अतएव अग्रे प्रक्षति यद समर्थ एव किम्? समर्थयोः अर्थात यदा उभयोः धातोः समानार्थकत्वं नास्ति तर्हि कथं भूतं कर्म पदस्य या कथं भूतस्य कर्म पदस्य प्रयोगे वाक्ये, कथं भूतस्य कर्मणः वाक्ये प्रयोगे या कर्मवाचकस्य पदस्य वाक्ये प्रयोगे व्यवहारस्य क्रय विक्रय व्यवहारस्य अथवा पणस्य च प्रतीतिः न भवति। एवं भूतं कर्मवाचकं पदं वाक्ये दातव्यम्, येन कर्मणा व्यवहारस्य प्रतीतिर्नैव भविष्यति अथवा पणते इत्यत्रापि अथवा क्रीडायाः प्रतीतिर्नैव भविष्यति। तदेव उक्तं सलाका व्यवहारः। सलाका व्यवहारः इत्यत्र अत्र हि व्योपसर्गक ह्री धातोः गणना अर्थः विद्यते। अत्र हि व्योपसर्गक ह्री धातोः अर्थः कः विद्यते? गणना इति। तो यतः विउपसर्गक ह्री धातोः व्यवोपसर्गक ह्री धातुः गणनार्थकः, पण धातुस्तु न गणनार्थकः। पण धातुः सर्वदा द्यूतक क्रीडार्थकः एव। पण धातुः सर्वदा क्रीडार्थकः एव, किन्तु व्यव उपसर्ग विशिष्टः ह्री धातुः कदाचित् गणनार्थकः भवति, कदाचित् च व्यवहारार्थकः भवति। यदा व्यव इत्युपसर्ग विशिष्टस्य ह्री धातोः
सतरूपम कर्मपदम प्रयुज्यते तदा तदा क्रय विक्रय व्यवहार से प्रतीति यदा च न तादृशं तादृशं कर्म दीयते वाक्ये किंतु सलाका इति पदं दीयते तदा व्यवहारः इत्यत्र व्यवहारः इति पदेन गणनायाः प्रतीतिः न भवति। व्यवहार इत्यत्र क्रय विक्रय व्यवहारस्य प्रतीतिः न भवति किंतु गणनायाः प्रतीतिः। गणनार्थके पण धातु समानार्थकत्वं व्यव उपसर्गकः ह्री धातौ नास्ति अतः न तत्र षष्ठी किंतु द्वितीया सलाका व्यवहारः गणना इत्यर्थः अग्रे लिखितमेव। ब्राह्मण गणनम स्तुतिः अर्थात अत्र स्तुतिपरकः अत्र ही व्यव उपसर्गक ह्री धातुः स्तुतिपरकः विद्यते ब्राह्मण गणनम स्तुतिः इत्यर्थः। तो ब्राह्मण गणनम स्तुतिः इत्यर्थः अस्य कथनस्य इदमेव तात्पर्यं यदत्र व्यव उपसर्गकः ह्री धातुः पण धातु समानार्थकत्वे नास्ति अतो न षष्ठी कर्मणि न षष्ठी किंतु द्वितीया भवति। अथ च गण सलाका व्यवहारः अभेदार्थकत्वात् अत्र सलाका व्यवहारः इत्यत्र इति पदं समस्तं पदं विद्यते। अथवा एवमपि वक्तुं शक्यते यदि व्यवहारः इति शेषे षष्ठी यदा शेषे षष्ठी तदा समासः भवति यदा शेषे षष्ठी न भवति किंतु विशेष सूत्रेण षष्ठी तदा समासः न भवति। अग्रे हम इदं मतम् उपस्थापयिष्यामि। दिवस्तदर्थस्य इत्यस्मिन् सूत्रे व्यवहारिपणोः समर्थयोः इत्यस्य अनुवृत्तिः अतः व्यवहारिपणि समानार्थस्य दीव्यतेः कर्मणि षष्ठी विभक्तिः भवति इति सूत्रार्थः भविष्यति। दीक्षितः लिखति द्यूतार्थस्य क्रय विक्रय रूप व्यवहार्थस्य च दिवः कर्मणि षष्ठी स्यात् इति। तो विचारयन्तु द्यूतार्थस्य क्रय विक्रय रूप व्यवहारार्थस्य च अयम् अर्थः कस्य? द्यूतार्थकः धातुः कः? क्रय विक्रय रूप व्यवहारार्थकः धातुः कः? तो क्रय विक्रय रूप व्यवहारार्थकः धातुः व्यव उपसर्गकः ह्री धातुः वि अव इत्युपसर्गकः ह्री धातुः। द्यूतार्थकः धातुः पण धातुः। तो व्यवहार्य पणोः समर्थयोः संपूर्णस्य सूत्रस्य अनुवृत्तिः अस्मिन् सूत्रे आगच्छति किंतु अत्र अर्थानुवृत्तिः न तु शब्दानुवृत्तिः। अत्र हि किम् अर्थानुवृत्तिः भवति व्याकरणे पदद्वयं कदाचित् शब्दानुवृत्तिः भवति कदाचित् च अर्थानुवृत्तिः भवति। यदा यस्मात् सूत्रात् यत् पदम् अनुवर्तते तस्मिन् सूत्रे तस्य पदस्य यः अर्थः निर्धारितः तमर्थं परित्यज्य शब्दमात्रस्य अधिकारः शब्दमात्रस्य अनुवृत्तिः क्रियते चेत् शब्दानुवृत्तिः। यदि अर्थविशिष्टस्य शब्दस्य यस्माद् यद् अनुवर्तते तस्मिन् सूत्रे तत्पदस्य यः अर्थः निर्धारितः तदर्थ विशिष्टस्य शब्दस्य अनुवृत्तिः क्रियते चेत् अर्थानुवृत्तिः अधिकारः भवति चेत् अर्थाधिकारः इति। तत्र अत्र हि दिवस्तदर्थस्य इत्यनेन तत्पदेन परामर्शः कर्तव्यः अनुवृत्तिः कर्तव्या। तत्र तत्पदेन कस्य व्यवहारिपणोः समर्थयोः। तो पूर्व सूत्रे समर्थयोः इत्यस्य समर्थयोः इति पदस्य यः अर्थः तदर्थ विशिष्टस्य अनुवृत्तिः।
किंतु व्यवह्री धातोः अनुवृत्तिः न भवति। किंतु व्यवह्रीति धातोः यः अर्थः, पणिति धातोः यः अर्थः, तदर्थकः एव दिव धातुः गृह्यते। यतोहि अस्मिन् सूत्रे दिव पदस्य साक्षात् उपादानं कृतम्। अतः एकस्मिन् अंशे अर्थानुवृत्तिः, एकस्मिन् अंशे शब्दानुवृत्तिः इति अत्र भेदः। एवं रीति तदेव एतस्मादेव कारणात् अयमर्थः दीक्षितेन लिखितः यद् द्यूतार्थस्य क्रय विक्रय व्यवहारार्थस्य च दिवः कर्मणि षष्ठी स्यात्। अतः सामान्येन अर्थः अयं भवितुमर्हति यद् व्यवह्री पणि समानार्थकस्य, व्यवह्री पणि समानार्थकस्य दिव्यतेः कर्मणि षष्ठी विभक्तिः भवति। उदाहरणमस्ति शतस्य दीव्यति, शतस्य दीव्यति, सहस्रस्य वा दीव्यति। तो शतस्य दीव्यति दिव क्रीडा विजुगीषा इत्यादि अर्थे दिव धातुः वर्तते। तो यदा क्रीडा अर्थः तदा दिव धात्वर्थ क्रिया निरूपितं यत् कर्म, यतो क्रीडायाः साधनमपि सत् एव। सत्पदेन सत्पदजन्यः यः अर्थः द्रव्यरूपं लोके रूप्यकम् इति उच्यते। एवं रीत्या तो दिवधात्वर्थ क्रिया निरूपितं यत् कर्म सत् इति तस्मिन् कर्मणि यत्र षष्ठी विभक्तिः भवति सतस्य दीव्यति इति। यदा यदा दिवधातुः क्रीडार्थकः नास्ति, यतोहि दिव क्रीडा विजुगीषा कांति गति इत्यादि अर्थः उक्तः वर्तते धातुपाठे। तो यदा स्तुत्यर्थकः दिवधातुः न क्रीडार्थकः तदानीन्तन काले न भवति दिवधात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि षष्ठी। तदैव उक्तं तदर्थस्य किं, तत् अर्थस्य किं, तत्पदेन व्यवह्री पणोः इत्यस्य परामर्शः जातः। अर्थात यदा दिवधातुः व्यवह्री पण समानार्थकः तदा एव व्यवह्री पण समानार्थकः यदा दिवधातुः तदा एव दिवधात्वर्थ क्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि षष्ठी। यदा नास्ति समानार्थकः अर्थात द्यूते अर्थे न विद्यते, क्रय विक्रय व्यवहारे रूपे अर्थे न विद्यते, तदा तु कर्मणि द्वितीया एव भवति, षष्ठी न भवति। तो स्तौति, अतएव अग्रे उक्तं तदर्थस्य किं ब्राह्मणं दीव्यति स्तौति इत्यर्थः। इदानीम् एकं प्रसङ्गम् उपस्थापयामि। प्रायः अधिगदर्थयेषां कर्मणि इति सूत्रादारभ्य कर्त्वर्थ प्रयोगे कालेधिकरणे इति सूत्रं यावत् अग्रे कथयिष्यामि अन्येषां सूत्राणां व्याख्यानं। किन्तु मध्ये एव एकं प्रसङ्गं कथयामि। तदर्थस्य किम् सूत्रकारेण सूत्रम् उक्तं दिवस्तदर्थस्य इति। तदर्थस्य प्रयोजनं प्रत्तं ग्रन्थकारेण दीक्षितेन ब्राह्मणं दीव्यति इति। एतेन आगतं किं, यत्र भवतु दिवधातुः नानार्थकः, यत्र दिवधातुः अथवा द्यूतार्थकः तत्र तु दिवस्तदर्थस्य इत्यनेन सूत्रेण षष्ठी भविष्यति। किंतु यदा तदर्थकः नास्ति अर्थात द्यूतार्थकः व्यवहारार्थकः दिवधातुः न वर्तते तदा द्वितीया भविष्यति। भवतु द्वितीया कर्म मत्वा उदाहरणं दत्तं ब्राह्मणं दीव्यति, अग्रे अर्थः अपि लिखितः स्तौति। स्तौति इति कथनेन इदमेव तात्पर्यं यदत्र दिवधातुः न द्यूतार्थकः न वा व्यवहारार्थकः किन्तु स्तुत्यर्थकः। किं यदि शेषे षष्ठी इत्यस्मिन् सूत्रे यदि उक्तं यद कर्मणः अपि शेषत्वेन विवक्षायां षष्ठी विभक्तिः भवति,
कर्मणः अपि शेषत्वेन अत्र शेषत्वेन विवक्षायां षष्ठी न जाता, विशेष सूत्रेण षष्ठी जाता। तो यदि कर्मणः इति शेषत्व विवक्षायां षष्ठी विभक्ति भवति चेत तदानीन्तन कालेपि ब्राह्मणस्य दीव्यति प्रयोगः भविष्यति। भवतु ब्राह्मणं दीव्यति, किन्तु भवतु दीव धात्वर्थ क्रिया निरूपितं कर्म ब्राह्मण पदे, किन्तु अस्य कर्मणः यदि शेषत्वेन विवक्षा क्रियते तदा षष्ठी विभक्ति भविष्यति। ब्राह्मणस्य दीव्यति अयमेव वाक्य प्रयोगः साधु। शेषे षष्ठी इत्यनेन षष्ठी कृते सति ब्राह्मणस्य दीव्यति अनेन सूत्रेण यदि षष्ठी स्यात् तदापि ब्राह्मणस्य दीव्यति अयं प्रयोगः भविष्यति। कः भेदः वर्तते, को भेदः शेषे षष्ठी इत्यनेन सूत्रेण विधीयमाना या षष्ठी अथ च अधिगदर्थयेषां कर्मणि इत्यतः आरभ्य कृत्वर्थ प्रयोगे कालेधिकरणे इति अनुशासनं यावत् विधीयमानैः अनुशासनैः या षष्ठी तस्याः षष्ठ्याः को भेदः, तर्हि अयमेव भेदः वक्तव्यः यद् यत्र शेषे षष्ठी इत्यनेन सूत्रेण तत्तत् कारकाणां सम्बन्धत्वेन विवक्षायां षष्ठी विभक्तिः भवति तत्र समासः जायते। किन्तु अधिगदर्थयेषां कर्मणि इत्यतः आरभ्य कृत्वर्थ प्रयोगे कालेधिकरणे इति सूत्रं यावत् यदा षष्ठी विभक्तिः भवति कर्मणि कारके यदा षष्ठी भवति तत्र शेषत्वेन विवक्षायां न षष्ठी, कर्मणि कारके विशेष सूत्रेण षष्ठी। तो यदा विशेष सूत्रेण षष्ठी तदा तत्र समासः न भवति। अयमेव भेदः वर्तते शेषे षष्ठी इत्यनेन सूत्रेण षष्ठी विधानस्य अथ च अधिगदर्थयेषां कर्मणि इत्यतः आरभ्य कृत्वर्थ प्रयोगे कालेधिकरणे इति सूत्रं यावत् अष्ट सूत्राणि सन्ति। एतैः अष्ट सूत्रैः यदा षष्ठी विभक्तिः यस्मिन् वाक्ये कर्मवाचके पदे षष्ठी विभक्तिः जाता तदानीन्तन काले समासः न भविष्यति। अतः मातुः स्मरणम् इदमेव वाक्य प्रयोगः साधु, मातृस्मरणं न भवति। यदि मातृस्मरणं कदाचित् प्रयोगः कृतः वर्तते तदा तत्र शेषे षष्ठी वक्तव्या। एवमेव यदि ब्राह्मणस्य दीव्यति इति कदाचित् प्रयोगः कृतः वर्तते तदा शेषे षष्ठी अथ च तस्याः षष्ठ्याः समासः ब्राह्मण दीव्यति इति प्रयोगः भविष्यति। अयमेव भेदः शेषे षष्ठी अथ च अधिगदर्थयेषां कर्मणि इत्यतः आरभ्य कृत्वर्थ प्रयोगे कालेधिकरणे इति सूत्रं यावत् अष्ट सूत्रैः षष्ठी विधानस्य। इदानीम् अग्रे कथयामि। अग्रिममनुशासनं विद्यते विभासोपसर्गेति। पुनः एकां वार्तां कथयामि। वस्तुतः अहम् इदानीं वैयाकरण सिद्धान्त कौमुदीम् अध्यापयामि, किन्तु सत्यम् इदमस्ति यद् एतेषां सूत्राणां सम्यक् व्याख्यानं विभक्त्यर्थ निर्णये नामके ग्रन्थे वर्तते। यादृशं स्पष्टं व्याख्यानं विभक्त्यर्थ निर्णये नामके ग्रन्थे वर्तते, एतेषां सूत्राणां तादृशं स्पष्ट व्याख्यानं न कौमुद्यां वर्तते न वा काशिकायां वर्तते। इच्छा अस्ति यद् विभक्त्यर्थ निर्णयानुसारं विभक्त निर्णय नामकः यः ग्रन्थः तदनुसारं तदरीत्या अहम्
एतेषां सूत्राणां व्याख्यानं करवाणि, किन्तु यतः निर्दिष्टः निर्धारितः ग्रन्थः, अतः कदाचित् समयः, अग्रे कदाचित् समयः भविष्यति, कश्चन प्रसंगः आगमिष्यति चेत् तदा विभक्त्यर्थ निर्णय रीत्या एतेषां अष्टसूत्राणां व्याख्यानं करिष्यामि। अहम् एतदर्थं इमं प्रसंगं श्रावयामि, यद् ये जनाः शृण्वन्ति मां, तेषाम् अयं बोधः स्यात् यत् विभक्त्यर्थ निर्णये नामके ग्रन्थेऽपि एतेषां सूत्राणां सुस्पष्टं व्याख्यानं कृतं वर्तते। अतः यदि सम्यक् व्याख्यानम् अपेक्षते चेत्, सम्यक् व्याख्यानम् इष्यते चेत्, तदा अवश्यमेव एतेषाम् अष्टसूत्राणां व्याख्यानं विभक्त निर्णये द्रष्टव्यम्। अग्रिमम् अनुशासनमस्ति विभाषोपसर्गे इति। विभाषा उपसर्गे पदद्वयात्मकं विभाषा इत्येकं पदम्, उपसर्गे इति द्वितीयं पदम्। उपसर्ग व्याकरणे उपसर्गपदं शब्दशास्त्रीय संज्ञकं वर्तते, शब्दशास्त्रीय संज्ञाबोधकं पदं वर्तते उपसर्गीति। इति भवन्तः जानन्ति एव, यद् उपसर्गपदेन 21 प्रादिगणपठितानां 21 शब्दानां ग्रहणं भवति, किन्तु तदा एव प्रादिगणपठितानां 21 शब्दानां प्रपरादिशब्दानां उपसर्गसंज्ञा भवति यदा तेषां क्रियया सह सम्बन्धः। यदि क्रियया सह सम्बन्धः नास्ति चेत् प्रादिगणपठितत्वेऽपि तेषाम् उपसर्गसंज्ञा न जायते। अतः उपसर्गपदेन प्रादिगणपठितानां 21 शब्दानां ग्रहणं कर्तव्यम्। विभाषापदेन, विभाषापि शब्दशास्त्रीय संज्ञाबोधकं पदमेव, नवेति विभाषा इत्यनेन विभाषा संज्ञा कृता वर्तते। अतः विभाषापदेन भावाभाव अन्यतर विधायकत्वं विभाषात्वम् इति लक्षणमपि कृतं वर्तते। इदानीं विभाषा इति यदि पूर्वसूत्रापवादः, पूर्वयोगापवादः विभाषोपसर्गे अस्य सूत्रस्य यदुदाहरणं दत्तं शतस्य शतं वा प्रतिदीव्यति, तर्हि दिवधात्वर्थक्रिया निरूपितं यत् कर्म तस्मिन् कर्मणि कारके षष्ठी विभक्तिः तु दिवस्तदर्थस्य इत्यनेन सूत्रेणैव भवति। अस्य सूत्रस्य का उपयोगिता? तो तदेव ताम् उपयोगितामेव कथयति यद् पूर्वयोगापवादः। पूर्वयोगः वर्तते दिवस्तदर्थस्य। दिवस्तदर्थस्य इत्यत्र उपसर्गस्य संयोगः नास्ति। अत्र हि उपसर्गस्य संयोगः, उपसर्गः संसृष्टः। तो यदा उपसर्गस्य संसृष्टत्वं वर्तते, उपसर्गस्य संबन्धत्वं वर्तते, तदा दिवधात्वर्थक्रिया निरूपितं यत् कर्म भवति तस्मिन् कर्मणि कारके षष्ठी विभक्तिः विकल्पेन भवति। एवं रीत्या उपसर्गे सति दिवस्तदर्थस्य कर्मणि कारके विभाषा षष्ठी विभक्ति भवति। अस्य सूत्रस्य अयमर्थः उपसर्गे सति दिवस्तदर्थस्य कर्मणि कारके विभाषा षष्ठी विभक्ति भवति। शतस्य प्रतिदीव्यति, उदाहरणं दत्तं शतस्य प्रतिदीव्यति। यदा च न षष्ठी कर्मणि कारके तदा द्वितीया विभक्तिः शतं प्रतिदीव्यति इति। अग्रिमम् अनुशासनं विद्यते प्रेस बृहोर् हविषो देवता संप्रदाने। प्रेस बृहोर् हविषो देवता संप्रदाने। अत्र पूर्वं देवता संप्रदाने इति पदस्य विचारः करणीयः, अनन्तरं हविषः इति, अनन्तरं प्रेस्य बृहोर् इति। तर्हि यद्यपि संप्रदान पदमपि व्याकरण शास्त्रीय संज्ञाबोधकं पदं, किन्तु संप्रदान पदं देय अर्थे विद्यते। संप्रदान पदं स्वत्व
निवृत्ति स्वस्वत्व ध्वंस स्वस्वत्व निवृत्ति पूर्वक पर स्वत्वोत्पत्ति अनुकूल व्यापारार्थक एव दान पदस्य अयमेव अर्थः क्रियते। किंतु संप्रदानमित्यत्र संप्रदानमित्यनेनापि सह एव अर्थः स्वस्वत्व निवृत्ति पूर्वक परसत्वोत्पत्ति अनुकूलो व्यापारः। एवं रीत्या संप्रदानस्य यत् कर्म तच्च कर्म हविरूपं कर्म। यदि हविरूपम कर्म देवताम उद्दिश्य दीयते, यदि हविरूपम कर्म देवताम उद्दिश्य दीयते तदा अनेन सूत्रेण कर्मणि कारके षष्ठी। किंतु कर्मणि कारके षष्ठी इत्युच्यमाने कस्याः क्रियायाः कर्म भवितव्यं यस्मिन् कर्म कारके षष्ठी विभक्ति भवति तदा उक्तम प्रेस ब्रूहोः इति। प्रेस ब्रूहोः, प्रेस इति रूपम, प्रेस इति क्रियावाचकं पदम दिवादिगण पठितः यह इस धातुः वर्तते तस्य लोट लकार मध्यम पुरुषस्य एक वचनस्य इदं क्रियावाचकं पदम। इदं प्रेस इति क्रियावाचकं पदम, प्रेस इति क्रियावाचके पदे दिवादिगण पठितः इस धातुः विद्यते। अथ च लोट लकार मध्यम पुरुषस्येक वचनञ्च। एवं रीत्या इस धातोः लोट लकार मध्यम पुरुष एक वचनस्य इदं रूपं प्रेस इति। एवं रीत्या तत्साहचर्यात् ब्रूह अपि, ब्रूहोरिति दत्तं, ब्रू अपि नाम ब्रू धातुरपि तादृशः एव गृह्यते। अर्थात तादृश अर्थात यत्र ब्रूहि व्यक्तायां वाचि उपसर्गस्य संबंधे कृते सति धात्वर्थे परिवर्तनं भवति इति अन्या कथा। किन्तु ब्रू धातोः लोट लकार मध्यम पुरुष एक वचनस्य क्रियावाचकं पदं यदा वाक्ये प्रयुक्तं भविष्यति तदा एव अनेन सूत्रेण कर्मणि कारके षष्ठी विभक्तेः विधानं करिष्यति। यदि प्राउपसर्गक इस धातोः दिवादिगण पठितस्य इस धातोः लोट लकार मध्यम पुरुष एक वचने लोट लकार मध्यम पुरुष एक वचने यत् क्रियावाचकं पदं निष्पद्यते, यत् क्रियावाचकं यादृशं स्वरूपं भवति क्रियावाचकस्य पदस्य तादृश क्रियावाचक पद सत्वे एव अर्थात लोट लकार मध्यम पुरुष एक वचनस्य क्रियावाचक पद सत्वे एव अनेन सूत्रेण कर्मणि कारके षष्ठी करिष्यति। एवमेव तत्साहचर्यात् ब्रू धातुरपि ब्रूय धातुरपि तादृशः एव ग्राह्यः। इदानीं दीक्षितः अर्थं करोति देवता संप्रदान के अर्थे। देवता संप्रदान के अर्थे वर्तमानयोः प्रेस ब्रूहोः कर्मणो हविषो वाचकात् शब्दात् षष्ठी स्यात्। हविषो वाचकात् अर्थात विरुद्धम् आगतम्, एकत्र गतं कर्मणः षष्ठी, कर्मवाचकात् कर्मकारकात् कर्मवाचकात् प्रातिपदिकात् षष्ठी। कर्म च कीदृशं भवितव्यं, कर्मपदेन कस्य प्रातिपदिकस्य ग्रहणं कर्तव्यं तद् व्यावृत्त्यर्थमेव उक्तं, तद् व्यावृत्त्यर्थमेव कथितं यद हविष इति। अर्थात यत्र प्रापूर्वक इस धातोः
मध्यम लोट लकार मध्यम पुरुष एक वचनस्य क्रियावाचके पदे प्रयुक्ते सति यत्र तद्धात्वर्थ क्रिया निरूपितं कर्मवाचकं पदम हविरिति भविष्यति। सा च हविः देवताम् उद्दिश्य यदि विधीयते तदा अनेन सूत्रेण षष्ठी विभक्तिः। अतः उदाहरणत्वेन उक्तं वाक्यं यद छागस्य अग्नये छागस्य हविषो वपायः मेधसः प्रेष्य। तो छागस्य हविषः प्रेष्य अनुब्रूहि। अग्नये छागस्य हविषो वपायाः मेधसः अनुब्रूहि इति कात्यायन श्रौत सूत्रमस्ति। यद दीक्षितेन दत्तम अग्नये छागस्य हविषो वपायाः मेधसः प्रेष्य अनुब्रूहि तर्हि इदं कात्यायन श्रौत सूत्रं विद्यते। अग्नये छागस्य हविषो वपायाः मेधसः प्रेष्य इत्येकं कात्यायन श्रौत सूत्रं 6-6-26 इति वर्तते। द्वितीयं च सूत्रं वर्तते यद अग्नये छागस्य हविषो वपायः मेधसो अनुब्रूहीति। तत्र दीक्षितेन किं कृतं यद द्वयोः सूत्रयोः यद क्रियावाचकं पदं विद्यते प्रेस अनुब्रूहि इति तद क्रियावाचकं पदमत्र उपात्तम् अथ च एकं वाक्यम् उपात्तम्। एकस्य सूत्रस्य एकं वाक्यम् उपात्तम्। तत्र हविषः इति पदे षष्ठी। यतोहि कर्मवाचकं पदं यदि हविः विद्यते सा च हविः यदि देवताम् उद्दिश्य प्रक्षिप्ता अस्ति तदा एव षष्ठी। अतः हविषः प्रेस हविषः अनुब्रूहि। इदानीं द्वितीयम् अनुशासनम् आगच्छति कृत्वर्थ प्रयोगे कालेधिकरणे। यद्यपि अस्य अनुशासनस्य व्याख्या मया दृष्टा किन्तु श्वः पाठयिष्यामि। अद्य इच्छा न भवति। बहुदिनानन्तरं पाठयितुमत्र उपस्थितोऽस्मि। अतः अस्माकमयं सिद्धान्तः यद अल्पारम्भः क्षेमकरः इति। यतः अवकाशानन्तरं पुनः पाठः अद्य प्रारम्भः जातः अतः अल्पारम्भः क्षेमकरः इत्युक्तिं मनसि निधाय इदानीम् अग्रिमस्य अनुशासनस्य व्याख्यानं नैव करोमि। श्वः कृत्वर्थ प्रयोगे कालाधिकरणे इत्यतः आरभ्य कर्तृकर्मणोः कृति इति विशिष्टं सूत्रं तेषां सूत्राणां तेषाम् अनुशासनानां व्याख्यानं करिष्यामि। अस्मिन् गणे ये संयुक्ताः सन्ति अन्ये अनेके इदानीम् अहं पश्यामि यद् अनेके आचार्याः अस्मिन् गणे संयुक्ताः तेषां समेषाम् आचार्याणां समेषां छात्राणां समेषां विदुषां समेषां व्याकरण शास्त्र पिपठिसूनाम् अहं हृदयेन स्वागतं करोमि। अनन्तरं च भगवन्तं विश्वनाथं प्रणम्य अन्नपूर्णाञ्च प्रणम्य नमामि विरमामि। धन्यवादाः। नमो नमः।